सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। विचिन्त्य उपदेष्टव्यम्। आसीत् पर्वप्रदेशे गान्धारः नाम देशः। तत्र महावीरो नाम नरपतिः राज्यं पालयति स्म। सः प्रजाः पुत्रवत् पालयति स्म। एकदा तत्र अत्यल्पा वृष्टिः अभवत्। तदा जनाः जलक्षामेण दुःखिताः जाताः। दुःखितान् तान् दृष्ट्वा राजा जलक्षामनिवारणार्थम् उपायम् अचिन्तयत्। मन्त्रिपरिषदम् आहूय सः जलक्षामनिवारणोपायं व्यचारयत्। तदा मन्त्रिणः प्रभो तालद्वयदघ्नं योजनविस्तीर्णं सरः निर्मातव्यम्, तेन जलक्षामस्य उपशमनं भवेत् इति। तच्छ्रुत्वा राजा तथैव सरः कारितवान्। वर्षकाले समागते विपुला वृष्टिः अभवत्। तदा तत्सर्वं जलं कासरम् आविशत्। तथापि तत्सरः तु शुष्कम् एव अवर्तत। न तत्र किञ्चिदपि जलम् अतिष्ठत्। तत् अवलोक्य राजा किमस्य कारणम्, एतन्निवारणे किं वा करणीयम् इति अचिन्तयत्। तस्मिन्नैव समये कश्चन ऋषिः तस्य सरसः समीपम् आगतः। राजा तं प्रणम्य फलादिभिः अपूजयत्। तेन सन्तुष्टः तपस्वी राजानम् अपृच्छत्, राजन्, त्वं दुःखितः इव दृश्यसे, किम् अस्य कारणम् इति। तदा राजा अवदत्, भगवन्, प्रजानां दुःखम् अपाकर्तुं महान्तं धनव्ययं कृत्वा एतत् सरः मया कारितम्। तत्र तु जलं बिन्दुमात्रेणापि न तिष्ठति। अतः अहं दुःखितः अस्मि। भवान् एतं प्रत्यवायं स्वतपःप्रभावेण यदि निवारयेत् तर्हि महान् अनुग्रहः कृतः भवेत् इति। तच्छ्रुत्वा ऋषिः अवदत्, राजन्, अत्र महान् प्रत्यवायः विद्यते। सरोवरस्य समीपे मातुः दुर्गायाः मन्दिरं विद्यते। तस्यै विशिष्टः उपहारः देयः। विक्रमौदार्यादि विशिष्टगुणोपेतस्य राज्ञः सकलाभिः योगशक्तिभिः सम्पन्नस्य कस्यचित् ऋषेः वा कण्ठरुधिरेण मिश्रितम् अन्नं तस्यै अर्पणीयम्। तथा कृतं चेत् अस्मिन् सरसि जलं न शुष्येत् इति। ऋषेः वचनं श्रुत्वा राजा क्षणं यावत् चिन्तयत्। विक्रमौदार्यादिगुणैः सम्पन्नः राजा सुदुर्लभः। तादृशैः गुणैः युक्तः ऋषिः अपि क्व प्राप्येत इति। तावता तस्य मनसि नूतनः विचारः अस्फुरत्। ऋषिः अयं योगशक्तिसम्पन्नः अस्ति एव। तया शक्त्या एव प्रत्यवायं ज्ञात्वा परिहारम् उक्तवान् अस्ति अयम्। अतः इममेव ऋषिं बलिं करोमि इति निश्चित्य कोशात् खड्गम् आकृष्य सः ऋषेः कण्ठं छित्त्वा तद्रक्तेन मिश्रितम् अन्नं दुर्गायै समार्पयत्। ततः वृष्टेः जलं सरसि अतिष्ठत्। सरोवरश्च समुद्रवत् अभासत। एवं यः परिहारस्य उपदेष्टा आसीत् सः एव मरणं प्राप्नोत्। अतः विवेकिभिः उच्यते, कालम् अवेक्ष्य एव नृपजनान् हितम् अहितं वा उपदेष्टव्यम्, अन्यथा उपदेष्टॄणाम् एव अपायः सम्भवेत् इति।